ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं
भं ऐं ह्रां जुं ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं
मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ ह्रौं ह्रीं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं ह्रां ह्रीं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं ह्रां जुं ॐ